प्रीत्या दैत्यस्तव तनुमः प्रेक्षणा सर्वथापि त्वामाराध्यन्नजितरचयन्नञ्जलिं सञ्जगाद मत्तः किं ते समभिलषितं विप्रसूनो वद त्वम् व्यक्तं भक्तं भवनमवनिं वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णो आप्यस्योऽसेकां शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासित त्वम् सर्वं देहीति तु निगदिते कस्य हास्यं न वा स्यात् विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वम् सर्वां भूमिं वृणु किममुनेत्यालपत्वां सद्रूप्यम् यस्मादर्पात्रिपदपरिपूर्त्य क्षमः क्षेपवादान् बन्धं चासावगमदतदर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैनापि तुष्ट्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामेऽथतोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणार्थम् मामादेयं हरिरयमिति व्यक्तमेवाबभाषे याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहम् दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यम् चित्रं चित्रं सकलमपि सत्पापयतोय पूर्वम् निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुरुषयः सामराः पुष्पवर्षम् दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् मुच्यैरुच्चैरवृतदवधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितो यैरसि च दपुनाद्यज्जलं विश्वलोकान् हर्षोत्कर्षासु बहुननृते खेचरैरुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरज्जाम्भवान् भक्तिशाली तावद्दैतास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपैतैरभवदनुचरैः सङ्गता भङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युध्यैरिति बलिगिरातेतपातालमापुः पाशैर्बद्धं पतगपतिना दैत्यमोच्चैरवादीः तातीर्येकं दिश मम पदं किं न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पं वदन्तम् प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीत्वाम् दर्पोचित्ते विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्ते स्तोत्रिदिव विजयी वासवत्वं च पश्चात् मस्यायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तम् विप्रैः सन्तानितमकवरः पाहि पातालयेश विप्रैः सन्तानितमकवरः पाहि पातालयेश।